ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ गीता ध्यानम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु देव्यास विशालबुद्धे पुल्लारविन्दाय पत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुगे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। भीष्मद्रोणतडा जयद्रथजला गान्धारनीलोत्पला शल्यक्रावती कृपेण वहनी कर्णेन वेलाकुला हस्वत्थामविगर्णघोरमकरा धीर्योद्धनावर्धिनी सोधीना खलु पाण्डवैरणनदी कैवत्तः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटम् नानख्यानककेशरम् हरिकथा सम्बोधनाबोधितम्। लोके सज्जनसड्पदैरगरहाः पेवीयमानं मुदा भूयात् पङ्कजं कलिमरभ्रत्वंसि न श्रेयसे। मूखं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोपदमहाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्धिः पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलनाशनम्। गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माविनिश्रुता। भारतामृत सर्वस्वं विष्णोर्वक्त्रात् विनिश्रुतम्। गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावाः दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं मगध। एकं शास्त्रं देवकी पुत्रकीदम् एको देवो देवकी पुत्र एव एको मन्दस्तस्य नामानि यानि कर्माप्येकन्तस्य देवस्य सेवा। शान्तागारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभृत्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदः शृण्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः आयन्ति यां सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुसुरासुरगणाः देवाय तस्मै नमः।
इति श्रीगीता ध्यानं सम्पूर्णम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता हत प्रथमोऽध्यायः। अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुधिस्सवः मामः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैदां पाण्डुपुत्राणाम् आचार्यमगतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराडश्च द्रुपदस्य महारथाः। दृष्टज्ञेदुश्चेकिदानः काशीराजस्य वीर्यवान् पुरुजेत्कुन्दिभोजस्य सैभश्च नरपुङ्गवः। युतामन्युस्य विक्रान्तः उद्धमौजास्य वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये दानि बोधात् विदोत्तमा नायका मम सैन्यस्य सैन्यार्थं दान् ब्रवीमि भवान् भीष्मश्च कर्णश्च कृपश्च समिजिञ्जयः अश्वत्थामा विकर्णश्च सौमदस्ते तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धा विशारदाः। अपर्याप्तं तदस्माकं फलं भीष्माभिरक्षितं पर्याप्तं त्रिविधमे देशं फलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं गुरुवर्थः पितामह सिंहनाथौ विनोद्योच्चैः सङ्घं तत्मौ प्रतापवान् तदसङ्घाश्च भैर्यश्च पणवानगोमुखाः सगसैव्याप्य अन्यन्त ससप्तसु मुलोऽभवत् तदस्वेदरि अयर्युक्ते मगधि स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ सङ्घौ पृथक् पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं तत्मौ महासङ्घं भीमकर्म विगोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवस्य सुघोषमणिपुष्पगौ काश्यस्य परमेश्वासाः शिखण्डी च महारथाः दृष्टद्युम्नो विराडश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदे आच सर्वदा पृथिवीपते सौभद्रस्य महाबाहुः सङ्घान् तद्मुः पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदरयदरात् न पश्य पृथिवीं चैव तुमुलो व्यनुनादयन् अदव्यवस्थितान् दृष्ट्वा दार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंवादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यम् इदमाह महीपदे। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युता यावदेदान्द्रियक्षेगं योद्धुकामानवस्थितान्
कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेगं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियसि केशवः। सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखदाः सर्वेषाञ्च महीषिताम् उवाच पार्थ पश्यैतान् समवेदान् कुरुनिधि तत्र पश्यसि तान् भर्ताः पितॄन्नाथ प्रदामहन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा ससुरान् सुहृदैः सैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टाः विषिदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युधिष्ठिरं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्य शरीरे मे रोमहर्षस्य जायते गाण्डीवं संसदे अस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं प्रमादीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षिषन्नः राज्यं भोगसुखानि च तयिमेव स्थिता युक्ते प्राणां त्यक्त्वा धनानि च आचार्यपितरपुत्राः तथैव च पितामहाः मातुला स्वसुरा पौत्राः शाला सम्बन्धिनस्तदाः एतान् अन्धुमिच्छामि किनोदोऽपि मधुसूदन अपि त्रैलोक्यराजस्य एतो किं नु मही कृते निगत्य धार्तराष्ट्राणः का प्रीतिस्य जनार्दन पापमेवाश्रये तस्मान् अत्वैदनाददायिनः तस्मान्नार्हवयम् अन्धुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं कथं यत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोहदचेतसः कुलक्षकृतं दोषं मित्रद्रोगे च पादकं कदन्नग्नेन मस्याभिः पावदस्मानि वर्तितं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्ण अधर्मोऽभिभवत्युदे अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलश्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियः दोषैरेतैः कुलज्ञानं वर्णशङ्करकारकैः उत्सात्यन्ते जातिधर्माः कुलधर्मास्य शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके निधयो वासाः भवति स्यानुशुश्रुमा अगो बाधमहत् पापं कर्तुं व्यवसिता वयं यत्राच सुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अस्त्रं शस्त्रपणायः धार्तराष्ट्ररणे हन्युः तन्मे क्षेमधरं भवेत्। सञ्जय उवाच
एवमुक्त्वार्जुना संज्ञे रथोपस्थ उभाविशत् विसृज्य ससुरं छावं सोगसंविघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्री परमात्मने नमः। हत तृतीयोऽध्यायः। साङ्ख्ययोगो नाम। सञ्जय उवाच तन्तदा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यदुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैप्यमास्माकमपार्थ नैतत्त्वयुपपद्यते। क्षुद्रां हृदय दौर्बल्यं त्यक्तोदिष्टा परन्तप। अर्जुन उवाच कथं भीष्ममहं संज्ञे द्रोणं च मधुसूदन इषुभिः प्रतियोष्यामि भूजारावरिसूदन। गुरून् हत्वा महानुभावान् श्रेयो भोक्तुं वैक्षमाभिगलोके। अर्थकामास्तु गुरूनिहैव भुञ्जीय भोगान् हृदिरप्रदिक्तान्। न चैतद्विद्मः कदरोऽन्गरीयः यत्त्वा जयामे यदि वा नो जयायुः। यानेव हत्वा न जिजीविषामः देवस्थिता प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषो बहुतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं चादिमान् त्वां प्रपन्नम्। न हि प्रपश्यामि ममामुनुत्यात् यच्छोगमुच्छोणमिन्द्रियाणाम् अवाप्य भूमावसपन्न न हि प्रपश्यामि ममानुयुत्याद्यशोगमुच्छोणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राजं सुराणामपि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योचयिरि गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः। श्रीभगवानुवाच अशोत्यनन्वशोषस्त्वं प्रज्ञावादां सभाषसे। कदासु नग कदासुंश्च नानुशोचन्ति पण्डिताः। न त्वेवागञ्जाधुनासं न त्वन्नेमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमतः परम्। देगिनोऽस्मिन् यदा देहे कौमारै यौवनञ्जरा तदा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। मात्रात् स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यः दांसि दीक्षस्व भारत। यं मे न व्यदयन्यते पुरुषं पुरुषर्षभ समदुःखसुगन्धीरं सोमृतत्वाय कल्पते। नाशदो विद्यते भावाः नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं तदम्। विनाशमव्ययस्यास्य न क्वचित् कर्तुमर्हसि। अन्धवन्द इमे देहाः नित्यस्योक्ता शरीरिणः। अनाशिनो प्रमेयस्य तस्माद्युत्यस्व भारत। येनैवेति हन्तारं यश्चैनं मन्यदेहदम्। उभौ तौ न विजानीतः नायं मन्ति न अन्यते।
न जायते म्रियते वा कदाचित् नायं भूत्वा भवितावना भूयाः अजो नित्यः शाश्वतोऽयं पुराणः नाहन्यते अन्यमाने शरीरे वेदा विनाशिनं नित्यं यज वेदा विनाशिनं नित्यं यजनेमजमव्ययम् कथं स पुरुषः पार्थ गङ्गादयति अन्तिकम् वासान्ति जीर्णानि यदा विगाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विगाय जीर्णान् अन्यादिशय्यादि नवानि देहि नैनं चिञ्चन्ति शस्त्राणि नैनं दगति पावकः न चैनं क्लेदयन्त्याप्यगा न शोषयति मारुतः अर्चेत्यो यदमव्योऽयम् अक्लेत्यो शोष एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमसिन्ध्योऽयम् अविकार्योऽयमुच्यते तस्मदेव विदित्वैनं नानुशोचितुमर्हसि अथ शैनं नित्यजातं नित्यं वा मन्यते मृतं तथापि त्वं महाभागो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तदैव चान्यः आश्चर्यवश्चैनमन्यः शृणोति श्रुत्वा ज्ञेयं वेद न चैव कच्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि तद्धर्ममपि चावेक्ष्य न विगम्बितुमर्हसि धर्म्यार्थेयुच्छाश्रयो यत् क्षत्रियस्य न विद्यते यदुरुच्छाय शोभवर्णं स्वर्गद्वारामपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामण करिष्यति ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति देव्ययां सम्भावितस्य चाकीर्ति मरणादतिरिच्यते भयाद्रणादु भरतं मांसन्ते त्वामहारथाः येषाञ्च त्वं बहुमदाः भूत्वा यास्यति लाघवम् अवाच वातांश भगून् वदिष्यन्ति तव हीदः निन्दन्तस्तव सामर्थ्यं ततो दुःखधरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभो लाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा देभिकिदा साङ्ख्ये बुद्धियोगे त्विमं शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहि विक्रमणोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते मगधो भयात् व्यवसायात्मिका बुद्धिः एकैक गुरुनन्दन बहुशगायनान्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्य विभश्चितः वेदवादारदा पार्थ नान्यदस्तीति वादिनः कामात्मानस्वर्गपराः जन्म कर्म बलप्रदां क्रियाविशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां दयाभकृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निद्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान्
यावानत्त उदबाणे सर्वः संवृदोतके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्य मा फलेषु कदाचन मा कर्मफलये दुर्भूः मा ते सङ्गो स्वकर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समा भूत्वा समत्वयोग उच्यते दूरेण हवनं कर्म बुद्धियोग धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाफलहेतवः बुद्धियुक्तो जगादीग उपेसकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा देमोगकलिलं बुद्धिव्यतितरिष्यति तदा गन्धासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नादे यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुनोवाच चिदप्रज्ञस्य का भाषा समधिस्थस्य केशव सिदति किं प्रभाषेत किमासीदौ विरेद किम् श्रीभगवानुवाच प्रजाहति यदा कामन् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना दुष्टगतितप्रज्ञश्चोच्यते दुःखे स्वनुद्विग्नमनाः सुखेषु विगतस्पृगः वीतरागभयक्रोधः सिदधिर्मुनिरुच्यते यः सर्वत्राणाभिस्नेहः तत्तः प्राप्याशुभाशुभं नाभिनन्दनि न त्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते छायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियाद्यप्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततोऽपि कौन्तेय पुरुषस्य विभस्थितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीद मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गा सञ्जायते कामः कामक्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिविभ्रमः स्मृतिभ्रांशत् बुद्धिनाशः बुद्धिनाशः प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरान् आत्मवैश्वर्यविधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयशान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणामिचरतां यन्मनोनुविधीयते ततस्य हरति प्रज्ञां वायो नाम विभाम्बसि तस्मात् यस्य महाभागो निक्रोधानि सर्वशः इन्द्रियाणीन्द्रियाद्यप्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जाग्रति संयमि यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानमसलप्रतिष्ठं समुद्रमाभः प्रविशन्ति यत्वत् तत्त्वत्कामायं प्रविशन्ति सर्वे शशान्तिमाप्नोति न कामकामी विगाय कामन्यः सर्वान् भूमं शरदि निःस्पृहः निर्ममो निरहङ्कारः शशान्तिमधिगच्छति एषा भ्रामेति पार्था नैनां प्राप्य मुमुच्यति स्थित्वास्य मन्दकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदि
श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्री परमात्मने नमः। हत तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् कर्मणस्य मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिर्मोहयसीव मे ततेकौ वद निश्चित्य येन श्रेयोगमाप्नुयाम्। श्रीभगवानुवाच लोकोऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कच्चिक्षणमपि जादुदिष्टाद्य कर्मकृते कार्यदेयवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य या आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते। यत्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कामेन्द्रिय कर्मयोगम् असक्तः स विशिष्यते। निदयं कुरु कर्मत्वं कर्म ज्यायो कर्मणः शरीरयात्राभिचते न प्रसिद्धेद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञा प्रजा दृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसवित्यत्वम् एष वो द्विष्टकामधुक् देवान् भवय दानेन ते देवा भवयन्दुवः परस्परं भावयन्दः श्रेयो परमाप्स्यत इष्टा भोगानि वो देवः तास्यन्ते यज्ञभाविताः तैर्दत्तनप्रदैभ्यः यो भुङ्क्ते तेन एव सः यज्ञशिष्टासिनः सन्दगमुच्यन्ते सर्वकिल्बिषैः पुञ्जते ते त्वं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि वर्जन्यदन्यसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयदीगयः अगायुरिन्द्रिया रामः मोहं पार्थ स जीवति यस्वात्मरतिरेव स्यात् आत्मतृप्तस्य मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यन्य विद्यते नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कच्चिदर्धव्यभासयः तस्मात् सतक्तः सततं कार्यं कर्म समाचर असक्तो याचरं कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनगादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थासि कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदि केहन्न वर्तेयं जादुकर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उस्सीदेयुरिमे लोकाः न कुर्यं कर्म चेदहं सङ्गरस्य च कर्ताश्याम् उपहन्यामि भा प्रजाः सक्तः कर्मण्य विद्वांसः यदा कुर्वन्ति भारत कुर्यात् विद्वांस्तदा सक्तः चिकीर्षु लोकसङ्ग्रहम्
न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तत्त्वविद् महाभागो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णाविदो मन्दन् कृष्णविन्ना विचालयेत् मयि सर्वाणि कर्माणि सन्न्यात्यात्मचेतसा निरासे निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावान्तो न सूयन्तगा मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदप्यसूयन्तगा नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं श्रेष्ठते श्वासाः प्रकृते ज्ञानवानपि प्रकृति यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयो न वशमागच्छेदव्य अस्य परिबन्धिनौ श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितान् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अधक्केन प्रयुक्तोऽयं पापाञ्चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा वेद्येन मियवैरिणं धूमेन व्रियते वह्निः यदादर्शो मलेन च यदोल्बेनावृतो गर्भः तदा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनं तस्मात् स्वमिन्द्रियाण्यादौ नियम्य परदर्शभ पाप्मानां प्रजहिज्ञेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं भूत्वा संस्थप्यात्मनमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। कृष्णार्पणमस्तु।